दिनकरवदनं तीक्ष्णदंष्ट्राकराळं रं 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 रम्यतेजम् गिरिचलनकरं कीर्तिपञ्चादिभद्रं रं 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 राजयोगम् सकलशुभनिधिं सप्तवेगाळवेद्यं रं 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 राक्षसान्तम् सकलदिशयशं रामदूतं नमामि खं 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 खड्गहस्तम् विषज्वरहरणं वेदवेदान्तदीपं खं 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 खड्गरूपम् त्रिभुवननिलयं देवतासुप्रकाशं खं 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 कल्पवृक्षम् मणिमयमतुलं मायमायास्वरूपं खं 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 कालचक्रम् सकलदिशयशं रामदूतं नमामि इंद्रवन्द्यम् जलनिधिकलनं सौम्य साम्राज्यलाभम् इं सिद्धियोगम् रतजनसदयम् आर्यपूजाचिताङ्गम् इं सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इं चित्स्वरूपम् सकलदिशयशं रामदूतं नमामि साक्षिभूतम् विकसितवदनं पिङ्गलाक्षं सुरक्षं सं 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 सत्यगीतम् सकलमुनिरुतं शास्त्रसम्पत्करीयं सं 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 सामवेदम् विपुलसुललितं नित्यतत्त्वस्वरूपं सं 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 सावधानम् सकलदिशयशं रामदूतं नमामि हं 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 हंसरूपम् विकटमुखं सूक्ष्म सूक्ष्मावतारं हं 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 अन्तरात्मम् रविशशिनयनं रम्यगम्भीरवीमं हं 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 अट्टहासम् सुरवरनिलयम् ऊर्ध्वरोमं कराळं हं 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 हंसहंसम् सकलदिशयशं